अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं
सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा।